ॐ श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञविभागयोगः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ तद्विदः। क्षेत्रं क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। तत्क्षेत्रज्ञे यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचरा। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदावृतम्। अमानित्वमदम्भित्वम् अहिंसा क्षान्तिराजवम् आचार्योपासनं शौचं स्थैर्यमात्मा विनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च। जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनविष्वङ्गः पुत्रद्वारा गृहादिषु नित्यं च समचित्वत्वा शक्तिरव्यभिचारिणी विविक्तादेशसेवित्वम् अरितिर्जनसंसदि अध्यात्माज्ञाननित्यत्वम् तत्तज्ज्ञानार्थदर्शनम्। एतज्ज्ञानमिति प्रोक्तम् अज्ञानय्ये यदतोऽन्यथा ज्ञेयै यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते। अनादिमत्परं ब्रह्म न सतन्नासदुच्यते। सर्वतः पाणिपादं ततो सर्वतोक्षीरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च। बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मात्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितम्। भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णु ब्रह्मविष्णु च ज्योतिषामपि तज्ज्योति तमसः परमुच्यते। ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः। मद्भक्ता एतविद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धिः प्रकृतिसम्भवान्। कार्यकारणकर्तृत्वे
हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मे परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः य एव वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेजमजानन्तः श्रुत्वा नेभ्यः उपासते तेऽपि चातितरन्तेव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् तत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन्न हि सर्वत्र समवस्थितमीश्वरं न हि नास्त्यात्मनात्मानं तथो याति पराङ्गतिं प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति ततात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्तमनुपश्यति ततहेव च विस्तारम् ब्रह्म सम्पद्यते तदा अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सूक्ष्मात् यथा सर्वगतं सूक्ष्मात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृष्णं लोकमिदं रविः क्षेत्रं क्षेत्रि तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रयविभागयोगः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यतिष्ठन्ति च
सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता सत्त्वं रजस्तमम् इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकौ विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्तत्त्वज्ञानजौ विद्धि तमस्त्वत्त्वज्ञानजौ विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे संजयते रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूयः सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भाः कर्मणामशस्रुहाः रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिच्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलये याति देहभृत् तदोत्तमविदाल्लोकान् अमलोकान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढः योनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजतस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः नान्यन् गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परौ वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान्तीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखै विमुक्तो मृतमश्नुते कैर्लिङ्गैः श्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं श्रैतान् श्रीन् गुणानाति वर्तते किमाचारः कथं चैतान् श्रीन् गुणानति वर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च
मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निरुद्धानि काङ्क्षति उदासीनवदासीनः गुणर्यो न विचोल्यते गुणावर्तन्त गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थाः समलोष्टाश्मकाञ्चनाः तुल्यप्रिया प्रियो धीरः स्तुतिः तुल्यप्रिया प्रियो धीरः स्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्या त्रिमित्रारिपक्षयोः मानापमानयोस्तुल्या तुल्यो मित्रारिपक्षयोः सर्वारम्भः परित्यागे गुणातीतः स उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीतैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलं मदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तौ वेद स वेदवितो तदश्चूर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूल्याननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न न च तं प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता निवर्तन्ति भूयाः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणे निर्माणमोह जितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं ततो न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरै यदवाप्नोति यच्चाप्युत्कामतीश्वर यच्चाप्यप्युत्कामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुषु स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितौ वापि भुञ्जानौ वा गुणान्वितं विमूढानानुपश्यन्ते पश्यन्ति ज्ञानचक्षुषाः यतन्तो योगिनश्चैनं पश्यन्त्यात्मानव
पश्यन्त्यात्मानव्यवस्थितम् यतन्तो योगिनश्चैनं पश्यन्त्यात्मानव्यवस्थितम् यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त चेतसः यदादित्यगतं तेजः जगद् जगद्भासयतेऽखिलम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् घामविश्य च भूतानि धारयाम्यसमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वरसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिताः प्राणापानसमायुक्ताः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टः मत्तः श्रुतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षराश्चाक्षर एव च द्वाविमौ पुरुषौ लोके क्षराश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्तन्याः परमेत्मात्युदावृताः यो लोकत्रयमाविश्य भिवित्तवय ईश्वरः यस्मात्क्षरमतितोऽहम् अक्षरादपि चोत्तमाः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेव सम्मूढः जानाति पुरुषोत्तमम् स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्या बुद्धिमान् स्यात् कृतकृतश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगौ व्यवस्थितिः ध्यानन्दमश्चयज्ञश्च स्वाध्यायस्थपहार्ज्वम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलो लुप्तम् मार्दवम् हीरचापलम् तेजः क्षमधृतिः शौचम् अद्रोहो नातिमानिताः भवन्ते सम्पदन् दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धायासुरीमथ माशु च सम्पदन् दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्ताः आसुरं पार्थ मे शृणु
प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् एतां दृष्टमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः एतां दृष्टमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरम् धम्बमानामदान्विताः मोहाद्गृहीत्सद्ग्रामग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधः परायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्से मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतौ अतः शत्रुः अनिश्ये चापरानपि ईश्वरोऽहमहं भोगे सिद्धोऽहं बलवान् सुखे अढ्योऽपि जनवान् अस्मि पुण्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ते नरकेषु च आत्मसम्भावितस्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः ममात्मा परदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं विश्वितः क्रूरान् संसारेषु नराधमान् क्षिपाम्याजस्रमाशुभान् आसुरिष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामः प्रापैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदम् द्वारन्नाशनमात्मनाः कामः क्रोधस्तथा लोभः तस्मादेतत् प्रियं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्धारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्माच्छास्त्रं प्रमाणन्ते कार्यकार्यौ व्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ सप्तदशोऽध्यायः। श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्णा सत्त्वमाहो रजस्तमः त्रिविधा भवति। श्रीभगवानुवाच त्रिविधा भवति श्रद्धाः देहिनां सा स्वभावजा
सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्चद्दः स एव सः यजन्ते सात्विका देवान् यक्षर यक्षरक्षांसि राजसाः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः माञ्चा माञ्चैवान्तशरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियाः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्या सुखप्रीतिवर्धना आयुः सत्त्वबलारोग्यः सुखप्रीतिवर्धनाः रस्यास्तिग्नाः स्थिरारुद्याः आहारः सात्विकप्रियाः कट्वं ललालवणात्युत्या तीक्ष्णतूक्षविदाहिनाः कट्वलल्लवणातुष्ट्या तीक्ष्णरूक्षविदाहिनाः आहारः राजसश्रेष्ठाः दुःखशोकानुमयप्रदाः यातयामं गतरसं भूते पर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य विच्छते यष्टव्यमेवेति मनः समाधाय स तात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरसश्रेष्ठं तय्यज्ञौ विद्धि राजसं विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरु प्राज्ञपूजनं शौषम देवद्विजगुरु प्राज्ञपूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसां च शारीरं तप उच्यते अनुद्वेगकरौ वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायं व्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मा विनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधन्तरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं मूढाग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदावृतं धातव्यमिति यद्धानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्धानं सात्विकं श्रुतम् यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः धीयते च परिक्लिष्टं तद्दानं राजसंस्कृतम् आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदावृतम् ॐ तत्सदिति निर्देशः
ब्रह्मणस्त्रिविधश्रुतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदावृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलयै यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षभिः सद्भावे साधुभावे च सदित्येतः प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदति चोच्यते कर्म चैव तदर्थीयम् सदत्येवाभिधीयते अश्रद्धया हुतं दत्तं तमस्तत्त्वं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसन्न्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागौ विचक्षणाः त्याज्यन्न दोषवदित्येके कर्म प्राहुर्मनीषिणाः यज्ञदानतपः कर्म न त्याजमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषौ व्याघ्रा त्रिविधं सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म भयात्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वा समाविष्टः मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागे सत्यागीत्याभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्या त्यागिनां प्रीत्या न तु सन्न्यासिनं क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्यकृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानां तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायौ वा विपरीतौ वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम्
आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते। हत्वापि साहिमाल्लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः। रोचते गुणसङ्ख्याने यथावत् शृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते। अविभक्तौ विभक्तेषु तज्ज्ञानौ विद्धि सात्विकम्। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानौ विद्धि राजसम्। यत् कृष्णवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पञ्च तत्तामसमुदावृतम्। नियतं सङ्गरहितम् अरागद्वेषतः कृतम्। अफलाप्रेप्सुना कर्म यत् सात्विकमुच्यते। यत्तु कामे स्पुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदावृतम्। अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम्। मोहदाराभ्यते कर्म यत्तामस उच्यते। मुक्तसङ्गोहनहौवादे धृत्युत्साहसमन्वितः सिद्धसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः। हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। आयुक्तः प्राकृतस्तब्दाः शठो नैष्कृतिकोलसः। विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धिर्भेदं कृतश्चैव गुणतस्त्रिविधं शृणु। रोचमानमशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये। बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी। यया धर्ममधर्मं च कार्यं च कार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसे। अधर्मं धर्ममिति या मन्यते तमसावृता। सर्वर्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। धृत्या यया धारयते मनः प्राणेन्द्रियक्रियः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलकाङ्क्षी धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चिति दुर्मेधाः धृतिः सा पार्थ तामसी। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ। अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति। यत्तदग्रे विषमिव परिणामे मृतोपमम्। तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम्। विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम्। विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम्। परिणामे विषमिव तत्सुखं राजसंस्कृतम्। यदग्रे चानुबन्धे च
सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदावृतं न तदस्ति पृथिव्या वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् यदेभिः स्यात्रिभिर्गुणैः ब्राह्मणक्षत्रियाविषां शूद्राणां च परन्तप कर्माणिः प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिर्राजर्वमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजोधृतिद्राक्षं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिगौरक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं से स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिभूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयोन् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दूषेण धूमेनाग्निरितावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दाद्विनिविषयां त्यक्त्वा रागद्वेषौ युधस्य च विविक्तसेवी लघ्वाशी यतवक्खाय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहः विमुच्ये निर्गमं शान्तः ब्रह्मभूयाय कल्पते ब्रह्मबुद्धः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यति अत चेत्त्वमहङ्कारान् श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्यहिति मन्यसे मिथ्यैषौ व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यते स्वभावजेन कौन्तेय निबुद्धस्य स्वेन कर्मणा कर्तुं न नेच्छसि ह्यन्मोत्तिष्ठस्येव तत् कर्तुं नेच्छसि ह्यन्मोहात् करिष्येव शोऽपि तत् ईश्वरः सर्वभूतानां
हृद्देशेऽर्जुन तिष्ठते भ्रामयन् सर्वभूतानि यन्त्ररूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्ति स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातम् गुह्यतरं मया विमृशैत्वे विमृश विमृशैत्वेतस्तदशेषे विमृशैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तः मध्याजे मां नमस्कुरु मामे वैश्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकौ शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मायोऽभ्यसूयते य इमं परमं गुह्यं मद्भक्तेष्टविधास्यते भक्तिं मया परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मान् अन्यप्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाह इष्टं साम्यति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभालोकान् प्राप्नुयात् पुण्यकर्मणा सोऽपि मुक्तः शुभालोकान् प्राप्नुयात् पुण्यकर्मणा कच्चिदेतच्छ्रुतं पार्थ त्वय्यैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धाः तत्प्रसादान्मयाच्युता स्थितोऽस्ते गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहौ वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम् अश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादोच्छ्रितवान् गुह्यमहन्त व्यासप्रसादप्रैतत्तात् व्यासप्रसादुत्वान्नेतत् गुह्यमहं परं योगं योगेश्वरात् कृष्णाः साक्षात् कथयतः स्वयं राजन् संस्कृत्य संवादमिममद्भुतम् केशवार्जनयो पुण्यम् हृष्यामि स मुहुर्मुहुः राजन् संस्कृत्य संवादमिममद्भुतम् केशवार्जनयो पुण्यम् हृष्यामि च मुहुर्मुहुः तच्च संस्कृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः तच्च संस्कृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम ॐ श्री तत्सदिति श्रीमद्भगवद्गीतासु
उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकौ शरणौ व्रज, अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ಸ್ವಾಮಿ ಭಗವಂತ ಕಾಪಾಡ್ಕೊಂಡಪ್ಪ. ನಮಸ್ತೆ ಭಗ್ನಿ.